नीलचन्द्राललाटकाय नमः पूर्णचन्द्राललाय नमः नीलकुटिलालकशेखराय नमः सौन्दर्यसीमाय नमः गृहस्कस्तूरीतलकोज्ज्वलाय नमः धगद्गगायमानोच्चमनी सीमन्तभूषणाय नमः अल्पसन्नज्योतिकाय नमः सप्तकाञ्जलविद्योतविद्युत्पुञ्जापसादिकाय नमः अक्षरकालदेजोगमनीकञ्चुपदारण्ये नमः नानामणिगणाक्षत्तौद्यविचित्रमिणहारण्ये नमः असङ्ख्ये सुखस्तस्य सर्वासुरजपूजनाय नमः मल्लिका पारिजातादि दिव्यपुष्पसगन्धिताय नमः श्रीरङ्गलजाय नमः पूज्याय नमः गोत्रं भगवद्गीता सर्वस्य ईश्वरमनामस्तभगवान् अयवारुतस्य भ्रमण नवीन्द्रबाबुतस्य वेंकटेश्वरनामस्य श्रीरामकृष्णामस्तभगवान् दर्गोत्रमस्य श्रीमन्नारायणामस्तभगवान् दर्गोत्रमस्य नागलक्ष्मीनामस्तभगवान् किट्टिलगोत्रमस्य भास्करनामस्तभगवान् किट्टिलगोत्रमस्य नमः वरप्रदाय नमः अनेकात्मने नमः वीरवन्दने नमः आर्द्रलोकाभयप्रदाय नमः आकाशराजवरदाय नमः दामोदराय नमः जगत्पालाय नमः जगन्मङ्गलराजिकाय नमः शान्ताय नमः श्रीमते नमः रुकुन्दपदिकमाय नमः क्षमां शीघ्रं सम्भवान् अनुग्रहपदां क्षेमनगावलिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि करणं लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोत्थरां पद्मवतीकानन्दामलक्ष्मीं वसुप्रदां शुभामरिण्यप्राकारां समुद्रविरां दयां नमामि मङ्गलादेवीं सर्वोपरिवारिणीं नवदुर्गा महाकालीं ब्रह्मविष्णुवात्मकां त्रिकालज्ञानसम्पन्नां नमामि वनेश्वरीं लक्ष्मीं श्रीभद्रां जगन्नाथेश्वरीं दासोभूतसमस्तदेवतां लोकैकदीपाङ्कुरां श्रीमन्मण्डल जय श्रीमनारायण ఒకసారి వినాలమ్మా వినాలి ఒకసారి ఈ ధనుర్మాసం నెలలో కూడా మీరందరూ కూడా చక్కగా మా కుటుంబం ఈ పట్ల మిగతా వాళ్ళు కూడా సాయంకాలం మండపంలో भाषा